भवद्भ्यः सर्वेभ्यः शुभं व्यनज्मि। वयं आचार्यवर्येभ्यः नमः। महाकवि कालिदास प्रणीतं कुमारसम्भवं महाकाव्यम् आलोचयामः। तत्र पञ्चमः सर्गः सुललितः यादृशः महाकविना गुम्फितः उपनिबद्धः। तत्रापि पार्वती तपस्या इति तदेव विलोडयन्तः स्मः। गतश्लोकेन या पार्वती कठिनात् अति कठिनतमं तपः कुर्वती वर्तते, तत्कृतं तपः तपस्विनां कृत तपः अपि अतिशिष्ये अतिशीति इति। तपः एव केवलं जीवनलक्ष्यम् इति कृत्वा देव्या यादृशं तपः आचरितं तद् बहुभिः कविभिः अभिनन्दितं प्रशंसितं च अपरा काचिदपि नास्ति इति। कथं सा शरीरं ग्लपयति, कथं पीडयति इति अस्माभिः ज्ञातम्। इदानीम् अद्यतनस्य पद्यस्य यः सन्दर्भः तस्य आशयः एवमस्ति। तपस्यायाः उत्तरार्धे नाम तपस्यायाः परिणामकाले पार्वतीं तत्तपश्च परीक्षितुं ब्रह्मचारी वटुः कश्चित् प्रथमाश्रमं मत्वा आगतः इत्येव प्रसङ्गः वर्तते। तत् पश्यामः। 30तमः श्लोकः तद्यथा प्रगल्भवाक् ज्वलन्निव ब्रह्ममयेन तेजसा विवेश कश्चित् जटिलस्तपोवनं शरीरबद्धः प्रथमाश्रमो यथा शरीरबद्धः प्रथमाश्रमो यथा इति। एषः श्लोकः। अत्र आदौ पदानि विच्छिद्यन्ते। अथ अजिनाषाढधरः इत्यत्र सन्धिः स्पष्ट एव वाक् इति। तत्र ज्वलन्निव इत्यस्य आदिमस्य जकारस्य स्थित्या ककारस्य स्थाने गकारः जातः। प्रगल्भ वाग् तृतीयम् अक्षरम् जलां जशोन्ते ज्वलन इव ज्वलन इव। अत्र ज्वलन इव इत्यस्मिन् प्रयोगे ज्वलन्निव इति स्थितिः जाता। तत्र नुडागमः भवति। ह्रस्व अचि परे सति नम अ इ उ इत्यादि एकमात्रिके अच वर्णे परे सति तत्र पूर्वयः अस्ति नकारः
तत्र नुडागमः भवति। अस्मिन् अच्युतः अस्मिन् नच्युतः इति। नमो ह्रस्वादचि नमो नित्यम् इति। तेन अत्र नकारः। ब्रह्ममयेन इति तेजसा इति विवेश इति कश्चित् इति जटिलः तपोवनं शरीरबद्धः प्रथमाश्रमः यथा। प्रथमाश्रमो यथा इति जातं हसि च इति सूत्रेण हस प्रत्याहारस्य अत्र यकारः परे अस्ति, ततः पूर्ववर्तिन य उ अस्ति तत्र ओ इति आगतम्। विसर्गः रेफः एवं रीत्या तत् उत्तमं भवति हसि च इति सूत्रे। पुनः अत्र कश्चित् जटिलः स्तुत्वसन्धिः तकारस्य स्थाने अत्र जकारः। किमर्थं? तालव्यषकारस्य चवर्गस्य च परत्वे सति दन्तसकारस्य स्थाने तालव्यषकारः, तवर्गस्य स्थाने च चवर्गः भवति। अत्र तवर्गः वर्तते, अतः अत्र चवर्गे यः वर्णः वर्तते च छ जा तृतीयः वर्णः, तदेव अत्र तकारस्य स्थाने अभवत्। कश्चित् जटिलः इति। एवं पदच्छेदः। इदानीं पदपरिचयः भवतु। अथ इति शब्दः, अथ शब्दः अव्ययशब्दः आनन्तर्य अर्थे पठितः। अजिनाषाढधरः एवं भूतं पदं समस्तं वर्तते। अजिन आषाढ़ धरः अत्र पदत्रयस्यापि समासावस्था वर्तते। अजिनम् इति पदम्, अजिन इति पदम् अजिनं भवति अकारान्तः नपुंसक लिङ्गकः अजिन इति शब्दः। अजिनम् इति तदर्थः कृष्णमृगचर्म विशेषः। आषाढ़ इति शब्दः आषाढ़ः इति भवति। नक्षत्रेषु अन्यतमं नक्षत्रं विशाखा इति भवति। तत्तु तत्र मासेषु अन्यतमः मासः। अत्र आषाढ़ इति शब्दः कथं वर्तते? आषाढ़ इति शब्दात् अण् प्रत्ययः वर्तते आषाढ़, अकारान्तः पुल्लिङ्गः। तस्य अर्थः अत्र पलाशदण्डः इति। धरः, धरति इति धरः वर्तते ध्री शब्दात् अच प्रत्ययेन धरः। प्रगल्भवाक्, प्रगल्भा प्रगल्भ इति शब्दः प्रगल्भः प्रगल्भा विशेषण शब्दः। प्रौढ इति अर्थः। वाक् इति वाणी। प्रगल्भा वाक् प्रगल्भा चासौ वाक् यस्याः यस्य स भवति प्रगल्भवाक् इति। ज्वलन एव ज्वलदीप्तौ इति धातोः शत्रु प्रत्ययेन ज्वलन पुंसि भवति पुल्लिङ्गे। ज्वलन ज्वलन्तौ ज्वलन्तः। अत्र पुल्लिङ्गे प्रथमा विभक्तौ एकवचने। अस्य अर्थः भवति दीप्यमानः प्रकाशमानः इति। इव इति शब्दः अव्ययशब्दः सादृश्य ज्ञापकश्च। ब्रह्ममयेन तेजसा इति पदम्। ब्रह्ममयेन इति पदं तेजसा इत्यस्य विशेषणम्। ब्रह्म इति शब्दात्
मयट् प्रत्ययः वर्तते। ब्रह्ममयं पुंसि नपुंसि पुंसि ब्रह्ममयः, स्त्रियां ब्रह्ममयी, अत्र नपुंसि वर्तते। तृतीया विभक्तो एकवचनेन ब्रह्ममयेन। अस्य अर्थः ब्रह्मवर्चसेन। तेजसा, तेजस् इति सकारान्तः नपुंसकलिङ्गशब्दः। तेजः तेजसी तेजांसि एवं रीत्या एवं विधः कान्तिरूपस्य अर्थस्य वाचकः तेजस्तु वाचकः। तृतीया विभक्तो एकवचने तेजसा नाम कान्त्या। विवेश इति पदं विष्प्रवेशने धातोः विशति विशतः विशन्ति लटि तस्य लिट् लकारे विवेश विविशतुः विविशुः एवं प्रथम पुरुषे एकवचनस्य रूपं विवेश क्रियापदम्। कश्चित् इति पदं चन चित् इति भवन्तः जानन्ति एव प्रत्ययो। शन चित् इति प्रत्ययो अनिर्धारण काले होता है। किम शब्दात् किम इति सर्वादिगणे पठितः शब्दः तस्य पुंलिङ्गे कः इति भवति। कः इति शब्दात् चित् इति प्रत्ययः भवति। कश्चित्, अत्र कश्चित् कौचित् केचित् एवं रूपाणि चलन्ति अस्य। अर्थः कः अन्यः कः कोऽपि इति अनविधेय नामा यस्य नाम नास्ति, यस्य नाम ज्ञातं नास्ति। सनामा तु वर्तते किन्तु अनविधेय नामा। जटिलः इति शब्दः। जटा इति शब्दात् इलच् प्रत्ययेन जटिल इति शब्दः भवति। अस्य अर्थः जटाधारी, पुल्लिङ्गे एव जटिलः। तपोवनम् इति शब्दः समस्तः शब्दः। तपस्या निमित्तं वनं तपोवनम् इति अर्थः भवति। तपोवनं नपुंसक लिंगम पदं वर्तते। प्रथमा विभक्तौ एकवचने तपोवनम् इति। शरीरबद्धः एषः शब्दः अत्र प्रगल्भवाक् प्रथमाश्रमः इति ब्रह्मचारी विशेषताधायक शब्दः वर्तते। शरीरबद्धः अत्र शरीरम् इति शब्दः नपुंसक लिंगकं शरीरं शरीरे शरीराणि। देहः इति बद्धः बद्ध धातोः बदनाति इति बद् विलोडने तस्मात् त प्रत्ययेन बद्धः पुल्लिङ्गे भवति। शरीरबद्धः इत्यस्य अर्थः भवति शरीरधारी। शरीरधारी इति। समासस्थलानि न स्पृशामि अधुना तत्तु यथा कालं विवेचयिष्यामि। प्रथमाश्रमः प्रथम इति शब्दः सर्वादिगणे पठितः। प्रथम चरम अल्पार्ध कतिपय निवास्त इति सूत्रेण अस्य विकल्पतया सर्वनाम संज्ञा भवति। इति प्रथमः प्रथमो प्रथमे प्रथमः प्रथमो प्रथमाः इति। तो प्रथम शब्दः अकारान्तः पुल्लिङ्गः। विशेषण शब्दः आश्रम इति। आश्रमः
वर्णाश्रमचतुष्टयः सन्ति तत्र आश्रमः अवस्थाविशेषः प्रथमाश्रमः समासः वर्तते प्रथमाश्रमः शरीरबद्धः ब्रह्ममयेन एतत्तु अनन्तरं यथा यथा इति शब्दः सादृश्यादि व्यापकः अव्ययशब्दः एवं एतेषां शब्दपरिचयो भवति अधुना अन्वयः कथम् इति चेत् उच्यते अत्र कर्तृपदं स्वीकर्तव्यं क्रियापदं च स्वीकर्तव्यम् कर्ता वर्तते कश्चित् क्रियापदं वर्तते विवेश कश्चित् नाम अज्ञातनामा विवेश प्रवेशम् अकरोत् इति कर्ता वर्तते कश्चित् विवेश इति क्रियापदम् अन्यानि पदानि तु क्वचित् कर्तृपदस्य विशेषणानि क्वचिच्च करणपदानि सन्ति एवं कश्चित् विवेश कश्चित् इत्यस्य विशेषणं भवति प्रगल्भवाक् जटिलः शरीरबद्धः प्रथमाश्रमः ज्वलन् इति करणपदं वर्तते अत्र ब्रह्ममयेन तेजसा अत्र कर्तृपदं पुनः कर्तृपदस्य विशेषणम् एकं त्यक्तम् अजिनाषाढधरः इति सुन्दरः अन्वयः वर्तते अत्र सरलः अथ इति कालवाचकम् अथ अजिनाषाढधरः अथ अजिनाषाढधरः प्रगल्भवाक् ब्रह्ममयेन तेजसा ज्वलन् इव कश्चित् जटिलः शरीरबद्धः प्रथमाश्रमः विवेश एवं अत्र अन्वयः सुतरां स्पष्ट एव अथ अजिनाषाढधरः प्रगल्भवाक् ब्रह्ममयेन तेजसा ज्वलन् इव कश्चित् जटिलः शरीरबद्धः प्रथमाश्रमः यथा तपोवनं विवेश इति भवति अन्वयः व्याख्यानं क्रियते अधुना अथ नाम अनन्तरं कस्मादनन्तरम् इति भवति उक्त देवी महात्म्याद अनंतरम तो जो देवी कही गई हैं उनकी महिमा वर्णन के बाद ठीक है क्या था वहां उनकी जो देवी अत्यंत कठिन तप कर रही हैं शरीर को पीड़ित कर रही हैं ये तो यहाँ अथ शब्द से पहले जोड़ना पड़ेगा आपको संयोजक पद बोलना पड़ेगा पार्वती संबंधी कठिनतर तपस्यावलोकनाथ परम ठीक है अनंतरम थे पार्वती संबंधी कठिनतर तपस्यावलोकनाथ अथ इत्यस्य अर्थः तो पर अथ का अर्थ है अनंतरम तो पार्वती संबंधी कठिनतर तपस्यावलोकनाथ अनंतरम अथ इति परम ठीक है अथ शब्द से अर्थ अनंतरम तो पार्वती जी की कठिनतम तपस्या को देखने के बाद अजिनाषाढधरः अजिनाषाढधरः ब्रह्मचारिणः विशेषणं वर्तते ब्रह्मचारी यः प्रविष्टः तस्य विशेषणम् अजिनाषाढधरः सः कीदृशः अजिनाषाढधरः अजिनं नाम किं मृगविशेष चर्म मृगविशेष चर्म तो कृष्ण मृगः कश्चित् मृग
मृगस्य कोटि विशेष प्राणी अत्यंत उत्तमः मृगः कृष्णमृगः तस्य चर्म एव अजिनम् इति। अजिनम् इत्यस्य अर्थः चर्म भवति, किन्तु कृष्णमृगस्य चर्म अजिनम् कृष्णमृग चर्म। आषाढ़ः आषाढ़ः नाम पलाश दंडः इति। ब्रह्मचारी वर्तते, अतः सः उत्तरभागे ऊर्ध्वभागे किं धृतवान् अस्ति? अजिनम्। हस्ते किम् अस्ति? आषाढ़ः। धरः नाम धारकः। तो अजिनस्य आषाढ़स्य च धरः। अजिनस्य कृष्णमृग चर्मणः वस्त्रं वस्त्रं वस्त्रस्य अपि च आषाढ़स्य पलाशदण्डस्य च धारकः वर्तते। यः उत्तरीय वस्त्रत्वेन कृष्णमृगचर्मस्य वस्त्रं चर्मणः वस्त्रं धृतवान् अस्ति, दण्डत्वेन ब्रह्मचारी दण्डत्वेन च पलाशदण्डं च धृतवान् अस्ति, सः अस्ति अजिनाषाढधरः। अवगतम्? एवं अनन्तरं समासस्थले वच्मि। सः पुनः कीदृशः? प्रगल्भवाक्। प्रगल्भवाक् वाचि प्रगल्भता वर्तते, तस्य वाचि वाण्यां प्रगल्भता वर्तते, गंभीरः चतुरः। प्रगल्भा नाम प्रौढ़ा। कदा, कथं, किमर्थं, कस्मिन्, कथं व्यवहर्तव्यम् इति आशयम् अधिगम्य यस्य वाणी प्रगल्भा वर्तते। कदा, किम, कथम, ये ज्ञान नहीं है तो व्यक्ति बोलते ही रहेगा, उसकी वाणी का कोई महत्व नहीं है। इसलिए वाणी की महत्वता, वाणी की महिमा मंडन के लिए ये 4 स्टेप जो है, कदा, कथम, किम, किमर्थ, तो ऐसे जो इस प्रकार का विचार करके जो बोलता है उसकी वाणी प्रगल्भ होती है। प्रगल्भा नाम चतुर, वाक् नाम वाणी, यस्य सह जनाः प्रगल्भवाक् वर्तते। वाण्या प्रगल्भः नाम चतुरः इति। पुनः ज्वलनीव ब्रह्ममयेन तेजसा। ब्रह्ममयेन तेजसा ज्वलनीव वर्तते। सः ब्रह्मचारी वटुः हस्ते आषाढ़ं धृतवान् अस्ति, पलाशदण्डं धृतवान् अस्ति, उत्तरीय वस्त्रत्वेन कृष्णमृगचर्म वस्त्रं धृतवान् वर्तते। यस्य वाक् वाणी प्रगल्भा वर्तते, अत्यन्तं चतुरा वर्तते, वाक् चातुरी वर्तते, यस्य तादृशी वाणीवान् वर्तते। पुनः ब्रह्ममयेन तेजसा ज्वलनीव एवं प्रतीयते सः वटुः ब्रह्ममयेन तेजसा कान्त्या। तेजसा नाम कान्त्या। कीदृशेन तेजसा? ब्रह्ममयेन। ब्रह्मणः आगतं वर्तते, ब्रह्मणः प्राप्तं वर्तते। नित्यं ब्रह्मणः उपासनया एव ब्रह्म तत्त्वं प्राप्तं वर्तते। तादृशेन तादृशस्य तत्त्वस्य यत् तेजः कान्तिः वर्तते, तया कान्त्या तेन तेजसा च ज्वलनीव द्यदीप्यमानः इव प्रतीयते एव। तो ब्रह्ममयेन नाम ब्रह्मचर्यत्वेन। तो तेजसा इति तृतीयान्तस्य पदस्य विशेषणं वर्तते ब्रह्ममयेन। तो ब्रह्मणः यद् आगतं वर्तते ब्रह्मवर्चसं, तो ब्रह्मवर्चसेन ब्रह्मचर्यमयेन ब्रह्मचर्ययुक्तेन तेजसा दिव्य आभया ज्वलनीव शोभायमान प्रतीयते वर्तते।
पुनः विवेश कश्चित् जटिलस्तपोवनम, विवेश कश्चित् जटिलस्तपोवनम। कश्चित, देखने में वो कैसे लग रहे हैं कि प्राप्त ब्रह्म से प्राप्त जो ब्रह्मचर्य रूपी जो तेज है, उस तेज से सर्वत्र विकसन, सर्वत्र जो है शोभायमान, इव कहा है, शोभायमान जैसे लग रहे हैं, ऐसा लग रहा है ब्रह्म तेज ही पृथ्वी पर आ गया। ये ठीक है। दूसरा, कश्चित जटिल, विवेश कश्चित जटिलस्तपोवनम। कश्चित यस्य नाम एतावता न ज्ञातम वर्तते। कश्चित, कश्चित पदेन तस्य नाम अपरिचयता, तस्य नाम्नः अनविधानं सूचितं वर्तते, किन्तु एतैः लक्षणैः सह एवं प्रतीयते ब्रह्मचारी इति। कश्चित् अभिहित नामा किंतु अनधिगत अनधिगत नामा वर्तते, यस्य नाम एतावता न ज्ञातम वर्तते। कश्चित् कोपि अनधिगत नामा जटिलः, जटिलः वर्तते। जटिलः नाम कठिनः नास्ति, अत्र जटायुक्तः, शिरसा कथं वर्तते, जटाधारी वर्तते, जटाधारी, भुजगपतिहारी, पशुपति, जटाधारी वर्तते। वृद्धाः केशाः इति जटा कथ्यन्ते, जटिलः नाम जटाधारी। किं करोति, शरीरबद्धः प्रथमाश्रमः, जटायुक्तः बृहज्जटाधारी, शरीरबद्धः, तेजः नास्ति ब्रह्म तेजः, किन्तु शरीरबद्धः इति, मूर्तिमान वर्तते, शरीरधारी वर्तते, शरीरधारी वर्तते, शरीरबद्धः। पुनः वयस्कः, समवयस्कः, वृद्धः, तरुणः इति कीदृशः, अवस्थायां सः कीदृशः आसीत्, तदर्थं महाकविः लिखति प्रथमाश्रमः, प्रथमाश्रमः अस्ति, यस्य आश्रमः प्रथमः वर्तते। आश्रमचतुष्टयम् इति व्यवस्था काचित् शास्त्रेषु प्रतिपादिता वर्तते। तत्र आश्रमः चतुर्विधाः, प्रथमः भवति ब्रह्मचर्याश्रमः, यस्य आश्रमः प्रथमः वर्तते नाम ब्रह्मचर्याश्रमः इति कथनेन ब्रह्मचारी इति अर्थः आयाति। प्रथमाश्रमः प्रविष्ट ब्रह्मचर्याश्रमः इति। किं करोति, तपोवनम, यत्र पार्वती तपः करोति अतः तद्वनं तपोवनं वर्तते। तपो निमित्तं यत् वनं तादृशं वनं तपोवनं। तपोवनं यथा तपोवनं विवेश, सह ब्रह्मचारी यथा तपोवनं विवेश। जैसे तपोवन में विवेश नाम प्रविवेश, प्रविष्टवान, प्रवेश किया है, इत्यादि जो लक्षण हैं, इन लक्षणों से यह पता लग रहा है कि कोई पुरुष जिसने जटा धारण की है, जिसने मृगचर्म धारण किया है, और जिसने पलाश का दंड धारण किया है, और जो शोभा में ऐसे प्रतीत हो रहा था जैसे कि ब्रह्ममय तेज से युक्त हो, ऐसा कोई जटाधारी और मूर्तिमान शरीरधारी और आश्रम जिसका प्रथम लग रहा था, ऐसा यथा तपोवनम विवेश, मानो
जैसे तपोवन में प्रवेश किया हो। कैसे लग रहा था? यथा तपोवनम विवेश, जैसे तपोवन में प्रवेश किया हो। यह मानो नहीं है, यथा तपोवन में, जैसे तपोवन में प्रवेश किया हो, यह अर्थ है। क्योंकि उक्तानि सर्वाणि अपि लक्षणानि, जटाधारित्वम, आषाढ़धरत्वम, अजिनधरत्वम, प्रगल्भ वाक्त्वम, शरीरबद्धत्वम, प्रथमाश्रमत्वम, एतानि सर्वाण्यपि लक्षणानि तादृशं जनम ब्रह्मचारिणम उद्घोषयन्ति, सह ब्रह्मचारी इति। किंतु शब्दतः ब्रह्मचारी नोपपादितः, अर्थतः सह ब्रह्मचारी इति इत्युपपादितः। शब्देन कुत्रापि उल्लेखः नास्ति स ब्रह्मचारी इति, किंतु अर्थदृष्ट्या तदाचार दृष्ट्या च सह ब्रह्मचारी इति महाकविः लिलेख। तादृशः जना यथा तपोवनम विवेश, जैसे तपोवन में प्रवेश किया हो वैसे ही देवी के पास पार्वती जी से मिलने आया। यह हिंदी में बोला जाए तो कैसे कहेंगे? अथ पार्वती जी की कठिन तपस्या का अवलोकन करने के बाद अजिनाषाढ़धरः, जिन्होंने उत्तरीय वस्त्र मृग चर्म धारण किया है, हस्त में पलाश का दंड धारण किया है, और प्रगल्भ वाणी जिनकी अत्यंत गंभीर है, चतुर है, ऐसे, और जो ब्रह्ममयीन तेजसा ज्वलनी, जो ब्रह्मचर्य रूप कांति से, तेज से सदा शोभायमान हो रहे हो, सदा शोभायमान जैसे लग रहे हो, ऐसे जो है कोई जटाधारी और शरीर से बद्ध, मानो शरीरधारी, प्रथम आश्रम की थी, ऐसा कोई यथा तपोवनम विवेश, जैसे तपोवन में प्रवेश करने आया। हरिओम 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 हरिओम। नेटवर्क मध्ये स्खलति, तथापि साधयामि। अस्तु, अत्र जटाभिस्तापसः इति व्याकरणस्य सूत्रविशेषः, कश्चित् सूत्रविशेषः। तत्र इत्थं भूतलक्षणे इति सूत्रस्य जटाभिस्तापसः इति उदाहरणं वर्तते। इत्थं इत्थं भूतलक्षणे इति सूत्रस्य उदाहरणतया प्रस्तुतं वर्तते जटाभिस्तापसः।
यैः हेतुभिः कश्चित् मूर्तिमान् जनः प्रतीयते ज्ञायते तादृशेषु हेतुषु तृतीया विभक्तिः भवति। तो ते हेतवः वस्तुतः तस्य जनस्य स्वरूपधायकाः एव भवन्ति। अतः लक्षणानि इति लक्ष्यते अनिदिति लक्षणम्। ब्रह्मचारिणः कानि लक्षणानि भवन्ति? लक्षणं चिह्नं लक्षणं स्वरूपमिति। तत्र स्मृतिग्रन्थेषु अस्माकं शास्त्रेषु बहुधा ऋषिभिः सविशदं प्रस्तुतं वर्तते। तत्र ब्रह्मचारिणः नियमस्तु भूयान् वर्तते, किन्तु तत्र अंशचतुष्टयं नितराम् अपेक्षितमस्ति। किं? दण्डः, चर्म, वस्त्रं, यज्ञोपवीतं, मेखला इति। तत्र त्रयः एव ब्रह्मचारिणः इति कश्चन आदेशः ब्राह्मणः, क्षत्रियः, वैश्यः इति। अत्र किञ्चित् बोधयामि। एते सामान्याः जनाः भवन्ति। यदा एतेषाम् उपनयन संस्कारः क्रियते तदा एतेषां संज्ञा द्विजातिः इति कथ्यते। द्वे जाति नाम जन्मनि यस्य सः द्विजातिः। द्विजातिः नाम ब्राह्मण क्षत्रिय वैश्यानां ब्रह्मचारिणः संज्ञा इति। तत्र स्मृतिग्रन्थे उक्तं वर्तते 8 वर्षं ब्राह्मणम् उपनयेत इति। नाम विप्र ब्रह्मचारिणः 8मे वर्षे उपनयनं, क्षत्रियस्य च 11, 11 राजन्यं, 12 विषः इति। 12 वर्षे वैश्यस्य युज्योपवीत संस्कारः भवति। सः कालः अतिक्रान्तो भवति चेत् तथा 16 विप्रस्य, क्षत्रियस्य च 22तमे वर्षे, वैश्यस्य च 24तमे वर्षे। एवं तस्य ब्रह्मचारिणः कीदृशः दण्डः इति। तत्र बिल्व पलाशः इति ब्राह्मणस्य, बिल्वस्य बेल के वृक्ष का दंड और पलाश का, वट और खैर क्षत्रियस्य, वट खैर क्षत्रियस्य, गूलर इति भवति वैश्यस्य, वैश्य ब्रह्मचारिणः। मृगचर्म इति चर्मवस्त्र विषये वस्तुतः वस्त्रम् एकम् उत्तरीयं भवति, ऊर्ध्वभागे ध्रियते, अपरं च भवति अधोभागे। अतः ब्राह्मणस्य ब्रह्मचारिणः कृते निर्दिष्टम् उत्तरीयवस्त्रं कृष्णमृगचर्म इति अजिनम् इति कथ्यते। तद् अधोवस्त्रे यद् धौतवस्त्रं भवति तद् सनस्य, सन इति पशुविशेषः, तस्य ऊर्णनिर्मितं भवति, केशनिर्मितं भवति, तद् धौतवस्त्रं भवेत्। तो कृष्णमृगचर्म उत्तरीयं भवति ब्राह्मणस्य, अधोवस्त्रं भवति सनस्य इति। तत्र क्षत्रियस्य किं भवति? रुरुमृगचर्म भवति। रुरुमृगः इति कश्चित्, मृगस्य कोटिः, रुरुमृग, तस्य चर्म क्षत्रियस्य। अधोवस्त्रं किं भवति? तस्य रेशम इति। वैश्यस्य उत्तरीयं भवति अज निर्मितं चर्म, अजस्य। अधोवस्त्रं भवति मेषस्य। एवं तत्र वस्त्रविषये निर्धारणं वर्तते। दण्ड वस्त्रविषये अत्र मेखला इति, ब्राह्मणस्य मुजमेखला, कुशमेखला, क्षत्रियस्य अस्मन्तक मौर्वी इति मेखला, वैश्यस्य सनमेखला इति।
एवं तत्र नियमाः ब्रह्मचारिणः कृते उक्ताः सन्ति। यज्ञोपवीतं भवति, यज्ञोपवीतं तत्र एतेषां त्रयाणां भवति। यज्ञोपवीतविषये यज्ञोपवीतस्य त्रीणि सूत्राणि तत्र नाम त्रयः तन्तवः भवेत्। नाम त्रिभिः तन्तुभिः निर्मितम् एव यज्ञोपवीतं भवेत् इति। कार्पास इत्यस्य भवति ब्राह्मण ब्रह्मचारिणः कृते कार्पासस्य, तस्य कृते वैश्यस्य सनस्य कृते। अत्र भवति रेशम इति एतस्य कृते। एवं रूपेण तत्र कः ब्रह्मचारी कीदृशः तत्तल्लक्षणैरेव अभिज्ञायते इति। अतः अत्र आषाढः इति उक्तः अस्ति, तद् वदिष्यामि। एकं यज्ञोपवीतम् अस्ति। यज्ञोपवीतविषये त्रिधा विचारः प्राप्यते। यज्ञोपवीतस्यैव नाम उपवीतं ब्रह्मसूत्रं सवितृसूत्रम् इति। यज्ञोपवीतविषये उपवीतम् इति प्रयुज्यते। उपवीतम् उपवीति प्राचीना वीति निवीति इति। उपवीति कदा भवति, प्राचीना वीति कदा भवति, निवीति कदा भवति। उपवीति तत् कथ्यते यदा वयं दक्षिणहस्ते यज्ञोपवीतं धारयामः, ऊर्ध्वं कुर्मः, वामहस्ते च अधः कुर्मः, तद्भवति उपवीति इति। देवादिकार्येषु सामान्यकार्येषु उपवीति इति कथ्यते। दक्षिणकर्णे खलु धारयामः, वामभागे च अधः कुर्मः एवं। प्राचीनावीति कुत्र भवति? तर्पणादिकार्येषु, पिंडदान कर्मसु। तदा वयम् अत्र वाम भागे ऊर्ध्वं कुर्मः, दक्षिण भागे दक्षिणहस्ते च अधः कुर्मः। तस्याः स्थितेः नाम प्राचीनावीति वर्तते। निवीति इति पदः, निवीति कदा क्रियते? यदा न तु दक्षिणे न च वामभागे अपितु कंठ मालावत् क्रियते, तदा भवति निवीति इति। याज्ञवल्क्य स्मृतौ तु विसर्जनादि कार्यक्रमे द्वयोः करणयोः यज्ञोपवीत गुम्फनस्य परिवेशनस्य प्रक्रिया वर्तते। एतत् किञ्चित् वक्तव्यम् आसीत्। इदानीम् अहं समास विषये वदामि। शरीरबद्धः, शरीरं बद्धं शरीरं यस्य सः शरीरबद्धः, बद्धं शरीरं यस्य सः शरीरबद्धः। अत्र बहुव्रीहि समासः वाहिताग्न्यादिषु सूत्रेण अत्र बद्धं शरीरम् इत्यत्र बद्ध इति पदस्य पूर्वप्रयोगः, किन्तु वाहिताग्न्यादिषु इति सूत्रेण बद्ध इति पदस्य पश्चात् प्रयोगः वर्तते। अतः शरीरबद्धः इति शरीरपदस्य उपसर्जनं जातम्। प्रथमः नाम पूर्वः आश्रमः नाम ब्रह्मचर्याश्रमः, यस्य सः प्रथमाश्रमः। जटिलः तुन्दादिभ्यः इलच् इति सूत्रेण तुन्दादिगणे पठितः जटाशब्दः वर्तते। तथा तादृशात् शब्दात् मतुवर्थे इलच् प्रत्ययः भवति। मतु नाम तदस्ति अस्य अस्मिन् इति मतु इति अर्थः। जटाः सन्ति अस्य इति जटिलः, वृद्धाः केशाः इति जटः, इलच् प्रत्ययः। अत्र तपोवनं, तपसः वनं, तपसेवनं, तपसि वनं, तत्पुरुष समासः। ब्रह्ममयेन तेजसा, ब्रह्ममयेन इति पदं समासः वर्तते। भवद्भिः प्रायः नाम पूर्वस्मिन् विषये
तत्प्रकृतवचने मयट् इति सूत्रं पठितम्। मयट् प्रत्ययः तत्र तत्प्रकृतवचने मयट् इति सूत्रस्य आशयः आसीत् प्रथम सुबन्त प्रातिपदिकात् प्रकृत नाम किमस्ति प्रस्तुतं प्राचुर्येण प्रस्तुतम् इति प्रकृत उपाधि के अर्थे वचने इत्यस्य अर्थः आसीत् स्वार्थे मयट् प्रत्ययः भवति। प्रथम सुबन्त प्रातिपदिकात् नाम प्रथमान्तात् सुबन्त प्रातिपदिकात् स्वार्थे प्रकृत उपाधि के अर्थे मयट् प्रत्ययः भवति। अन्नम प्रकृतम अन्नमयम् प्रकृतं नाम प्राचुर्येण प्रस्तुतम् इति। तद्वद् एव एकं सूत्रं वर्तते मयट् च। प्रकृतवचने मयट् इति सूत्रं स्वार्थे मयट् प्रत्ययं विदधाति। मयट् च इति सूत्रं ततः आगतः इत्यस्मिन् विषये मयट् प्रत्ययं विदधाति। केभ्यः अत्र हेतुभ्यः मनुष्येभ्यः हेतुभूतेभ्यः मनुष्येभ्यः। मयट् च इति सूत्रस्य अर्थः हेतुभूतेभ्यः मनुष्येभ्यः ततः आगतः इत्यस्मिन् विषये मयट् प्रत्ययः भवति। अत्र हेतुभूत नाम यस्मात् यद वस्तु आगतं तद वस्तु प्राप्त्यर्थं यः हेतुः तथा भूतात् शब्दात् मयट् प्रत्ययः भवति। ब्रह्ममयेन इति कुर्मः साधयामः। अस्य अर्थः ततः आगतः नाम ब्रह्मणः आगतं ब्रह्ममयं ब्रह्मणः आगतः ब्रह्ममयः ब्रह्मणः आगता ब्रह्ममयी एवं भवति। ब्रह्मणः आगतमस्ति ब्रह्ममयं ब्रह्मणः आगतम् इत्यस्मिन् अर्थे हेतुभूत शब्दः ब्रह्म शब्दः पंचम्यन्तः तस्मात् शब्दात् मयट् प्रत्ययः भवति। तो ब्रह्मणः आगतः ब्रह्मणः प्राप्तं यद् वर्तते ब्रह्मणः उपासना किं प्राप्यते ब्रह्म तेजस्त्वं प्राप्यते ब्रह्म वर्चस्त्वं प्राप्यते ब्रह्म वर्चस् मयट् प्रत्ययः। तो ब्रह्ममयेन इत्यस्य नाम ब्रह्मचर्येण ब्रह्मतत्त्वम् इति। प्रगल्भा नाम प्रौढ़ा वाक् यस्य सः प्रगल्भ वाक् प्रथमान्त। अजिना षाढधरः अजिनं चर्म विशेषः आषाढ़ः इति। तो अजिनं च आषाढ़श्च अजिना षाढौ धरति इति धरः धरति इति धरः अच प्रत्ययेन तयोः धरः नाम अजिनाषाढयोः धरः अजिनाषाढधरः एवं विग्रहवाक्यं कर्तव्यम्। आषाढ़ इति शब्दः कथमस्ति मासे पठितः आषाढ़ मासः आषाढ़स्य प्रथमदिवसे मेघमाश्लिष्टसानुम् इति। आषाढ़ः मासस्य संज्ञाविशेषः। तादृशात् आषाढ़ शब्दात् सूत्रं वर्तते विशाखाषाढात् अण् मन्थ दण्डयोः इति सूत्रं। तादृशात् सूत्रात् अण् प्रत्ययः भवति। कस्मिन् अर्थे अण् प्रत्ययः भवति कदा भवति इति सूत्रार्थः ज्ञातव्यः। तत्र मन्थ दण्डयोः मन्थरूपः अर्थः दण्डरूपः अर्थः यदा गम्यमानो भवति तदा विशाखा इति शब्दात् आशा इति शब्दात् अण् प्रत्ययः भवति। कस्मिन् अर्थे इति तद प्रयोजनम् अस्य इति अर्थे। तो विशाखा प्रयोजनम् अस्य वैशाखः इति भवति। तो आषाढ़ नाम आषाढ़ मासः। तो आषाढ़ः प्रयोजनम् अस्य इति आषाढ़ः पुंसि भवति। तत्प्रयोजनम् अस्ति इत्यस्मिन् अर्थे। तो चूड़ा है
प्रयोजन जिसका तच्चौड़म अथवा चौलम बनता है। तो चूड़ा है, चूड़ा प्रयोजनम यस्य सह चौड़ः अथवा चौलः कलयोरवेदः इति। चौलः चौलः तदेव आषाढ़ः प्रयोजनम अस्य इत्यस्मिन् अर्थे आषाढ़ शब्दात् अण प्रत्ययः भवति यदा मंथदंड रूपस्य अर्थस्य किं भवति ज्ञानं भवति अर्थात् अर्थः व्यङ्ग्यः भवति। तत्र दण्डरूपः अर्थः व्यङ्ग्यः वर्तते। आषाढ़ः अत्र आषाढ़ शब्दात् अण प्रत्ययेन आषाढ़ शब्दः दण्डविशेषवाचकः भवति। आषाढ़ नाम पलाशदण्डः इति। कथं तत्र प्रमाणं किम् अभियुक्तिः का तत् पालाशो दण्ड आषाढ़ः इति अमरकोशस्य। पालाशो दण्ड आषाढ़ः पलाशस्य दण्डः पालाशः भवति तदेव आषाढ़ः इति। एवं प्रयोगाः विहिताः सन्ति। अथ शब्दस्य पंचार्थाः ज्ञायन्ते एव मंगलानन्तरारम्भ प्रश्नकार्ष्णे स्वथोऽथ इति। मंगलम अर्थः आनन्तर्य आरम्भः प्रश्न प्रश्नं च इति इत्यादयः अर्थाः भवन्ति। तत्र ब्रह्मचारी विषये तु प्रमाणमपि वर्तते हारेण मेणीयं वा कार्ष्णं वा इति। केचित् ब्रह्मचारिणः मुण्डिनः भवन्ति केचित् च जटिलः भवन्ति। तत्र प्रमाणं किं वर्तते नाम ये केशान् अपि न धरन्ति ये च बृहतः केशान् धरन्ति जटाः धरन्ति तत्र उच्यते मुण्डो वा जटिलो वा स्यात् अथवा स्याच्छिखाधरः इति। ब्रह्मचारिणः मुण्डाः भवेयुः मुण्डित के किमस्ति मूर्धानः भवेयुः अथवा जटाधारिणः भवेयुः इति। अस्य श्लोकस्य सम्बन्धः वर्तते शिशुपालवध महाकाव्ये यदा आकाशमार्गात् देवर्षि नारदः यदा वैकुंठधाम्नि शेषशय्यायाम् आसीनं भगवन्तं विष्णुम् उपगम्य यदा आगच्छति तदापि तादृशी स्थितिः एव वर्तते या अत्र वर्तते। यत् किं वर्तते अथाजिनाषाढधरः प्रगल्भवाक् ज्वलन्निव ब्रह्ममयेन तेजसा विवेश कश्चित् जटिलस्तपोवनं शरीरबद्धः प्रथमाश्रमो यथा इति। अत्र साक्षात् ब्रह्मचारी इति शब्देन ब्रह्मचार पदार्थस्य किमस्ति सूचना नास्ति बोधः नास्ति। तत्रापि गतं तिरश्चीन मनुरुसारथे प्रसिद्ध मूर्धज्वलनं हविर्भुजः पतत्यदोधाम विसारि सर्वतः किमेत विद्याकुलमीक्षितं जनिः। तदनन्तरम् अन्यतमेन श्लोकेन उच्यते कृत्तिवासः देवर्षि नारदः अपि उपरिष्ठभागे मृगचर्म धृतवान् अस्ति तस्य जटाः सन्ति तस्य मूञ्जमेखला वर्तते। एतैः सर्वैरपि लक्षणैः सह ब्रह्मर्षिः देवर्षिः ब्रह्मचारी इति सूचना दत्ता। अत्रापि तथैव वर्तते। एषा वार्ता कुत्रापि वर्तते वा ब्रह्मचारी शिवः एव ब्रह्मचारी इति। आम् तत्र शिवपुराणस्य वाक्यानि सन्ति तत्र एवमेव प्रतिपादितं यत् पार्वत्याः दुस्साध्यं कठिनतरं तपः विलोक्य देवाः यदा भीताः जाता शम्भुं च प्रार्थितवन्तः तदा शम्भुः एव ब्रह्म आत्मानं ब्रह्मचारिणं कृत्वा तथा भूतां देवीं उमां परीक्षितुं फलं दातुं च संप्रदातुं च आगतः इति। एतैः श्लोकैः किम्
एतद् अत्र वर्णितं वर्तते। तपो विपाक काले ताम जिज्ञासुर भगवान शिवः। तपो विपाक काले ताम जिज्ञासुर भगवान शिवः ब्रह्मचर्य व्रतो ब्रह्मचर्य व्रतधरो विवेश तपसोचलम् अजिनाषाढ़धरो च प्रगल्भ वचनो मुने ज्वलन निव जटाधारी ब्रह्मज्ञा ब्रह्म तेजसा इति। एष एव आशयः अस्माभिः पठितः इति। एतावदेव उक्त्वा आशयं च सम्प्रेष्य वाग्मितायाः वाचश्च विरमामि। सादरं श्रुतवद्भ्यः सर्वे